पादारविन्दशतकम् 81-90 वसन्तं भक्तानाम् अपि मनसि नित्यं परिलसद् घनच्छायापूर्णं शुषिमपि नृणां तापशमनं न केन्दुज्योत्स्नाभिः शिशिरमपि पद्मोदयकरं नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणं कवीन्द्राणां नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापारं प्रकटनकलाकौशलनिधिम् अथ कुर्वन्नब्जं सनकभृगुमुख्यैर्मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्टि विजयते भवत्या कामाक्षी पुरितपदपङ्केरुहभुवां परागाणां पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचिं प्रसन्ने निःशेषं प्रतिफलति विश्वं गिरिसुते तव त्रस्तं पादात् किसलयमरण्यान्तरमगात् परं रेखारूपं कमलममुमेवाश्रितमभूत् जितानां कामाक्षीं द्वितयमपि युक्तं परिभवे विदेशे वासो वा शरणगमनं वा निजरिपोः गृहीत्वा याथार्थ्यं निगमवचसां देशिककृपा कटाक्षार्कज्योतिः शमितममता बन्धतमसः यतन्ते कामाक्षी प्रतिदिवसमन्तर्दृढयुतुं त्वदीयं पादाब्जं सुकृतपरिपाकेन सुजनाः जडानामप्यम्ब स्मरणसमये त्वच्चरणयोः भ्रमन्मन्दक्ष्माभृत् घुमुघुमितसिन्धु प्रतिभटाः प्रसन्ना कामाक्षी प्रसभमदरस्पन्दनकलाः भवन्ति स्वच्छन्दं प्रकृतिपरिपक्वाह्मणितं यः वहन्नप्यश्रान्तं मधुरनिनदं हंसकमसौ तमेवाधःकर्तुं किमिव यतते केलिगमने भवस्यैवानन्दं विददधपि कामाक्षि चरणो भवत्यास्तद्रोहं भगवति किमेवं वितनुते यदत्यन्तं तां यतिय अलसगति वार्तास्वपि शिवे तदेतत् कामाक्षीं प्रकृतिमृदुलं ते पदयुगम् किरीटैः सङ्घट्टं कथमिव सुरौघस्य सकते मुनीन्द्राणामास्ते मनसि च कथं सूचिनिशिते मनोरङ्गे मत्के विबुधजन सम्मोदजननी सरागव्यासङ्गं सरसमृदुसञ्चारसुभगां मनोज्ञा कामाक्षी प्रकटयतु लास्यप्रकरणं रणन्मञ्जीराते चरणयुगली नर्तकवधूः।